मित्राणि अत्र स्थानस्य नाम तपोवनमस्ति। अहं पूर्वम् उक्तवती। तर्हि मम पृष्ठतः गोदावरी नदी प्रवहति। मम पुरतः मन्दिरमस्ति, लक्षणमन्दिरमस्ति, लक्ष्मणस्य मन्दिरम्। अत्र इतः एतेन मार्गेण यदि सर्वे गच्छन्ति चेत् उपरि भारतसेवाश्रमः अस्ति। तत्र सर्वे तिष्ठन्तु। अहं तत्रैव तिष्ठामि। अहं किं वदामि, अहं वच्मि, सर्वे आगच्छन्तु, तर्हि ज्ञातुं शक्नुवन्ति कथं सुन्दरं दृश्यमस्ति। अस्तु, सर्वे पश्यन्तु मित्राणि, कथं शोभनं दृश्यमस्ति। उपरि पश्यन्तु, श्रीरामः, लक्ष्मणः, सीता सर्वे द्रष्टुं शक्नुवन्ति। अहं दूरतः दर्शयामि। अधः कथं रूपेण गोदावरी नदी प्रवहन्ती अस्ति, सर्वे पश्यन्तु। अहं तत्र स्नानमपि कृतवती बहु आनन्देन। तर्हि एवं मित्राणि, इदानीं मम पृष्ठतः सर्वधर्ममन्दिरमस्ति। मम पुरतः गोदावरी नदी प्रवहति। अत्र कोकिला गोदावरी सङ्गमः अस्ति। ततः गच्छन्तु उपरि मम वामतः, तर्हि सर्वे भारतसेवाश्रमं गन्तुं शक्नुवन्ति। अत्र लक्ष्मणस्य मन्दिरमपि अस्ति, यत्र शूर्पणखायाः नासिकां कर्तनं श्रीलक्ष्मणः कृतवान्। तर्हि अत्र यदि सर्वे तिष्ठन्ति चेत् सर्वं द्रष्टुं शक्नुवन्ति।